नमो नमः महोदय। नमः। आगत न आगतमासीत्। नमो नमः महोदय। अद्य कृतवान् तदा आगतम्। अद्य अहं बहु पूर्वमेव मया प्रेषितम्। प्रारम्भं कुर्मः महोदय। इदानीम् अद्य अस्यां 10 रूप्यकक्षायां मङ्गलाचरणं कर्तुम् अहं शुभङ्कर पाण्डेय महोदयं निवेदयामि। एषः महोदयः गतवर्षे एव विनोबा भावे विश्वविद्यालयतः स्नातकोत्तरं कृतवान् अस्ति। इदानीं निवेदयामि। श्री गुरुभ्यो नमः। ओम खड्गं चक्रगदेषु चापपरिघान् शूलं भुशुण्डिं शिरः शङ्खं सन्ददतीं करैस्त्रिनयनां शर्वाङ्गभूषावृताम् नीलास्मद्युतिमास्यपाददशकाम् सेवे महाकालिकाम् यामस्तौत्स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम्। श्री दुर्गादेव्यै नमः। धन्यवादः। इदानीम् अस्यां 10 रूप्यकक्षायाम् अद्य 10 रूप्यकस्य व्याख्यानस्य कृते अहं महोदयान् सादरं निवेदयामि। इदानीं महोदय। धन्यवादः। उत्कृष्ट रूपेण मङ्गलाचरणम् आसीत्। शोभनम्। अस्तु। 10 रूपके 4 प्रकाशाः सन्ति, अर्थात् 4 अध्यायाः सन्ति। तत्र नाम प्रकाशः इति अस्ति। तर्हि प्रथमस्य प्रकाशस्य विवरणम् अभवत्। तत्र अस्माभिः सन्ध्यङ्गानां विवेचनं त्यक्तमासीत्। यतोहि यदि एकैकस्य यदि विवेचनम् अभविष्यत् तदा बहु समयस्य आवश्यकता भविष्यति। अस्तु, तर्हि प्रथमे प्रकाशे यथा पूर्वमेव उक्तवान् अहम् आसम् यत् इदं वाक्यं 10 रूपकस्य बहु उत्कृष्टमस्ति। वस्तु नेता रसस्तेषां भेदकः इति। तर्हि त्रिभिः तत्त्वैः कस्यापि दृश्यकाव्यस्य विवेचनं कर्तुं शक्यते। अत एव प्रथमे प्रकाशे अनेन धनञ्जयेन वस्तुतत्त्वस्य विवेचनं कृतमस्ति। द्वितीये प्रकाशे तेन नेतृतत्त्वस्य विवेचनं कृतम्। तर्हि नेतृतत्त्वे न केवलं नायकः आगच्छति, अपि तु नायकस्य ये सहायकाः भवन्ति अथवा यानि पात्राणि भवन्ति तानि सर्वाणि अपि अत्र समाहितानि भवन्ति। तर्हि द्वितीय प्रकाशे नेतृतत्त्वस्य विवेचनमस्ति। तृतीये प्रकाशे रसतत्त्वस्य विवेचनं करणीयमासीत्, परन्तु तृतीये प्रकाशे अस्य ग्रन्थस्य नाम अस्ति 10 रूपकम् इति। अत एव तृतीये प्रकाशे आचार्येण धनञ्जयेन 10 रूपकानां संक्षेपेण विवरणं दत्तमस्ति। नाटकं प्रकरणम् इत्यादि रूपेण 10 रूपकस्य भेदाः सन्ति। तेषां भेदानां विवेचनं तृतीये प्रकाशे अस्ति। पुनश्च चतुर्थे प्रकाशे रसतत्त्वस्य विवेचनं कृतमस्ति। इत्थं
प्रथमे द्वितीये चतुर्थे च क्रमशः वस्तु नेता रसानां विवेचनमस्ति मध्ये तृतीय प्रकाशे 10 रूपकानि सन्ति तर्हि 10 रूपकानां विवेचनम् अस्ति। वस्तुतः 10 रूप मुख्यं प्रतिपाद्यं यदस्ति तत् वस्तुतत्वमेव अस्ति। हम नास्ति यत् अन्यत् नास्ति, परन्तु वस्तुतत्वस्य निरूपणे बहु महत्वपूर्णं योगदानम् अस्ति धनञ्जयस्य। तर्हि तत्तु जातम् अस्ति। अधुना अत्र द्वितीये प्रकाशे यः विषयः अस्ति सः नेतृतत्वविषयः अस्ति। अतः एव नायकः नायिका च नायकस्य सहायका प्रतिनायकः अथवा अन्यानि पात्राणि यानि भवन्ति तेषां सर्वेषां विवेचनम् अत्र अस्ति। तर्हि मुख्यतया नायकस्य विवेचनम् अस्ति, ऑनलाइन क्लास चल रहा है। नायिकायाः अपि विवेचनम् अस्ति। बोले तर्हि 14 द्वयोः अत्र हाँ विश्लेषणं 4 विशेषरूपेण मिनट अस्ति। क्वारंटाइन है। यः नायकः भवति सः नेता भवति, अर्थात सः कस्यापि रूपकस्य प्रधानं पात्रं भवति। तर्हि प्रधानपात्ररूपेण सः नायकः अस्ति, परन्तु नायकवत् अन्येपि तु भवन्ति। अत एव नायकः इति कथनेन न केवलं प्रधानपात्रस्य उल्लेखः भवति, अपि तु प्रधानपात्रवत् अथवा प्रधानपात्रस्य सहायकरूपेण ये भवन्ति तेषामपि सर्वेषां विवेचनम् अत्र भवति। तर्हि अत्र नेतृतत्वस्य विवेचने एतेषां तत्त्वानां विवेचनम् अस्ति, परन्तु प्रथमतया नायकस्य विवेचनं कृतमस्ति। नायकस्य अर्थात् नायक सामान्यस्य, सामान्यतया ये नायकाः भवन्ति तेषां कीदृशं रूपं स्यात्, कीदृशं के गुणाः तत्र भवेयुः इत्यादि रूपेण तस्य विवेचनम् अत्र कृतमस्ति। तर्हि नायकस्य स्वरूपं कीदृशं भवति, सामान्यस्य नायकस्य तस्मिन् विषये अनेन प्रारम्भे उक्तमस्ति। नेता विनीतो मधुरस्त्यागी दक्षः प्रियंवदः रक्तलोकः शुचिर्वाग्मी रूढवंशः स्थिरो युवा बुद्ध्युत्साहः स्मृतिप्रज्ञा कलान्वितः शूरो दृढश्च तेजस्वी शास्त्रचक्षुश्च धार्मिकः। अर्थात नायके एते सामान्या गुणा भवेयुः इति। के गुणा? तर्हि नेता तु संज्ञारूपेण अस्ति। अतएव नेता कीदृशः भवेत्? सः विनीतः भवेत्, नम्रः भवेत्, विनय संपन्नः भवेत्, मधुरः भवेत्, कर्कशः क्रोधी अनेन रूपेण सः न भवेत्, परन्तु स्वभावे सः मधुरः भवेत्। सः त्यागी भवेत्, सः दक्षः भवेत्, कस्मिन्नपि कार्ये सः दक्षता युक्तः भवेत्, सः प्रियंवदः भवेत्, प्रियवादी भवेत्। इत्थं प्रथम पंक्तौ
नेत्री गुणानां विवेचनम् अत्र अस्ति यत् नायकः कीदृशः भवेत् सः विनय संपन्नः भवेत् मधुरः भवेत् त्यागी भवेत् दक्षः भवेत् यमवदश्च भवेत्। अत्र एकां घटनां श्रावयितुम् इच्छामि। तत्र हास्यमपि आगमिष्यति पुनश्च केन प्रकारेण जनाः अध्यापनं कुर्वन्ति इति तस्य अहं रांची कॉलेज मध्ये आसम् पूर्वं, तदनन्तरं स्नातकोत्तर विभागे आगतः। वस्तुतः स्नातकोत्तर विभागस्य जन्म तु पश्चात् जातमस्ति। यदा अहम् आगतः तस्मिन्नेव वर्षे स्नातकोत्तर विभागस्य आरम्भः जातः रांची विश्वविद्यालये। तर्हि तत्र हिंदी विभागे अपि अहं अध्यापनं करोमि स्म। प्रायः नियमित रूपेण तत्र मम नाम अपि आसीत्, रूटीन् मध्ये मम नाम अपि आसीत्। अतः एव अहं वारं वारं तत्र गच्छामि स्म। नाम न कथयिष्यामि, परन्तु एकः प्रायः मत्तः वर्यः आसीत् शिक्षकः। अहं गतवान् तस्मिन् समये तत्रैव स्टाफ रूम मध्ये एव छात्राः न्यूनाः एव आसन्। स्नातक प्रतिष्ठायाः सः अध्यापनं कुर्वन् आसीत्। सः उक्तवान् यत् भवान् उपविशतु, अहं पाठयित्वा तदनन्तरं कुत्रापि अस्माभिः गमनम् आसीत्। तस्मिन् समये एषः एव विषयः आसीत्, नायकः कीदृशः भवति। तर्हि सः उक्तवान् नेता विनीतो मधुरस्त्यागी। सः उक्तवान् नेता भवति यः विनीतः भवति, मधुरस्त्यागं यः करोति। मधुरस्त्यागी अस्य सः अर्थं कृतवान् आसीत् मधुर रसस्य त्यागं यः करोति, अर्थात् मदिरापानं यः न करोति सः नायकः भवति। तस्मिन् समये तु अहम् उपविष्टः आसम्, मौनभावेनैव स्थितः। परन्तु यदा वर्गः समाप्तः अभवत् तदा अहम् उक्तवान्, सः तु मत्तः प्रायः 10 वर्ष सीनियर आसीत्। अहम् उक्तवान्, सर इस तरह से आप क्या ये पढ़ाते हैं मधुरस त्यागी? अरे नहीं पंडित, हम तो यही पढ़ाते आ रहे हैं इतने दिन से। हमने कहा कि ये मधुर रस त्यागी नहीं है, मधुर रस थोड़े ही है, वहां तो मधुरा प्लस त्यागी। हाँ सी, क्या बात बोल दी, हम तो आज तक यही पढ़ाते आए हैं, है ना। तो एकदम सम्यक रूपेण जनाः सन्धिं न कुर्वन्ति, सन्धि विच्छेदं न कुर्वन्ति, तदा अर्थस्य अनर्थः जायते। एषा सत्या घटना अस्ति। परन्तु तस्य विदुषः नाम अहम् अधुना नैव कथयिष्यामि। अस्तु, तर्हि इत्थम् अत्र अस्ति किं, मधुरः अर्थात् स्वभावेन सः मधुरः भवेत्, सः त्यागी भवेत्, इत्थमेव सः दक्षः भवेत्, कुशलः भवेत्, निपुणः भवेत्। कुशलः निपुणः एतेपि शब्दाः भाषाविज्ञान दृष्ट्या महत्वपूर्णाः सन्ति। कुशल शब्दः कथम् आगतः? कुशं लाति इति कला, अर्थात् कुशोत्पाटनं बहु कठिनं भवति स्म। तस्य उत्पाटने हस्ते भग्नता अपि जायते स्म। अतएव यः कुशं लाति सः कुशलः इति। परन्तु अधुना भाषायाम् अस्य अर्थविस्तारः जातः। कस्मिन्नपि कार्ये यः पटुः भवति सः कुशलः कथ्यते। तथैव प्रवीण, वीणावादने यः उचितः भवति स्म सः प्रवीणः इति आसीत्। अधुना प्रवीण शब्दः आगतः, कस्मिन्नपि कार्ये यः पटुः भवति। तर्हि तम् यः दक्षः अस्ति अर्थात् कुशलः अस्ति, कस्मिन्नपि कार्ये सः
दक्षतां प्रदर्शयति तादृशः नायकः भवेत्। नायकस्य एते सामान्याः गुणाः भवन्ति। पुनश्च प्रियं वद। प्रियं वद इति शब्दस्य कथं निर्माणं भवति? प्रियं वद खश इति सूत्रमस्ति। अस्तु, तर्हि पुनः रक्तलोकः शुचिर्वाग्मी रूढवंशः स्थिरो युवा। रक्तलोकः इत्यस्य अभिप्रायः अस्ति यः लोके प्रियः भवति। लोके यः प्रियः भवति तादृशः भवेत्। अर्थात सामान्य जनाः प्रायः सर्वे जनाः तस्य प्रशंसां कुर्वन्ति, तं प्रशंसन्ति, एतादृशः नेता भवेत्। यथा अस्माकं नरेंद्र मोदी महोदय अस्ति। अधुना प्रायः 83% जनाः तं प्रशंसन्ति, 83%। तर्हि इत्थं तस्य लोकप्रियता अस्ति। तर्हि सः भविष्यति रक्तलोकः, लोकप्रियः। शुचिसम्पन्नः स्यात्। तस्य कार्यम् इत्थं भवेत् यत् सः प्रतीयेत अपि यत् सः शुचिसम्पन्नः अस्ति। शुचिविषये विस्तरेण स्मृतिग्रन्थेषु शुचिः शुचिः शुचिता अतीव महत्वपूर्णा अस्ति। सर्वस्मिन् क्षेत्रे मानवः शुचिता सम्पन्नः भवेत्। परन्तु यः अर्थशुचिः स एव महत्वपूर्णः भवति इति मनुस्मृतौ उक्तमस्ति। योऽर्थशुचिः स शुचिः। यः अर्थे अर्थात धनस्य प्रयोगे यः स्वच्छतायुक्तः भवति, तस्य उपरि अङ्गुलीनिर्देशं न भवति, तादृशः जनः एव वस्तुतः शुचिसम्पन्नः अस्ति। तर्हि तं शुचिः परन्तु केवलम् अर्थशुचिः एव न, अर्थशुचिता सर्वोपरि अस्ति महर्षेः मनोः अनुसारं। परन्तु शुचिः अर्थात सर्वस्मिन् क्षेत्रे यः शौचं प्रदर्शयति सः शुचिः। वाग्मी नेतृगुणम् इदं महत्वपूर्णं। स एव नेता भवति यः सम्यक् रूपेण भाषणं करोति, भाषते यः सम्यक् रूपेण, सः वाग्मी। इत्थं वाग्मी भवेत्। सः सम्यक् रूपेण स्वविषयं स्थापयितुं वाण्या सः उत्कृष्टः भवेत्। इत्थं वाग्मी। रूढवंशः। अच्छा, भवतु अत्र ढ इति अस्ति, तस्यापि तस्मिन् विषये अपि किञ्चित् वक्तुम् इच्छामि। यत् संस्कृते, लौकिक संस्कृते ढ ड इत्यनयोः अधः बिन्दुः न भवति। अर्थात् अढ अड इति ध्वनिः संस्कृते नास्ति, लौकिक संस्कृते नास्ति। परन्तु आश्चर्यमस्ति यत् वैदिक संस्कृते एषः ध्वनिः अस्ति। पुनश्च संस्कृतात्
निःसृता या भाषा सन्ति प्रायः सर्वासु भाषासु ढ ड इत्यनयोः अधः ड बिन्दुः भवति एव। आश्चर्य, वैदिक भाषायाम् अस्ति, लौकिक संस्कृते नास्ति, परन्तु अन्यासु भाषासु आर्य भाषासु भारतस्य आर्य भाषायाः सन्ति तासु सर्वत्रापि ड ढ इत्यनयोः अधः बिन्दुः भवति। वेदेषु अस्य उदाहरणं कोऽपि कथयिष्यति? न? एक मंत्र है गुरुजी, कथयतु। उसमें है इड एहि यदीत एहि काम्य एहि मयि वह कामधरणं भूयात, वहाँ पे ड़ का हुआ उच्चारण गुरुजी। सत्यं सत्यं, परन्तु ड इत्यस्य ड इति उच्चारणं कथं जायते? शुक्लयजुर्वेदीय मंत्रास्ति। कथं भवति? कारणं किम्? भवान् कर्मकाण्डी अस्ति इति प्रतीयते, परन्तु ऋग्वेदस्य प्रथमे मन्त्रे एव इदम् उदाहरणमस्ति। अग्निमीळे देवं ऋत्विजं होतारं रत्नदातमं। अत्र अग्निमीळे पुरोहितं देवस्य इति गुरुजी। अग्निमीळे पूरा अत्र ओमग्निमीले पुरोहितं यज्ञस्य देवऋतजं होतारवत्नघातमम् इति प्रायः प्रथमं सूक्तम् अस्ति, मन्त्रम् अस्ति प्रायः। कथम् अभवत्? ये अग्निमीळे तो ऋग्वेद का आम्रफल युग्मरूपेण लिखितं भवति, अथवा महाराष्ट्री भाषायां तत्र लिपि मध्ये एषा लिपि विराजते। तस्य कः अभिप्रायः? कथं भवति? कन्नड भाषायामपि वर्तते, कन्नडमपि अस्ति। तत्र एक हेलु भवति, एक हेळु भवति। कथं भवति? एषः प्रश्नः अस्ति। ड ढ इत्यनयोः अधः बिन्दुः भवति। हिंदी भाषायाम् अहं प्रश्नं करोमि, ड और ढ के नीचे जो बिंदी है वो कहाँ होता है? और कहाँ ड के नीचे और ढ के नीचे बिंदु नहीं होगा? कोई हिंदी में ही बोले, हिंदी की बात मैं पूछ रहा हूँ। भारती महोदया, श्रवणं न भवति महोदय। श्रवणं न सम्यक् भवति। ड और ढ के नीचे बिंदु जो है वह कहाँ है और कहाँ क्यों है और क्यों नहीं है? हिंदी में महोदय, अहं प्रयासं करोमि। यत्र ड ढ इति भवति तस्मात् पूर्वं यदि स्वरः भवेत् चेत् तत्र ड ढ इत्यनयोः अधः बिन्दु इति भवति। अग्रे किं भवेत्? अग्रे हल् इति वर्णः भवेत्। ततः परं हल् हलनन्तरं स्वरः भवेत्। हलनन्तरं स्वरः भवेत्, तस्मात् पूर्वमपि स्वरः भवेत्, ततः अधः। तथापि भवान् तत्र तस्य पार्श्वे आगत्य स्थाने हलन्त भवति।
ढ इत्युक्ते सङ्केतमस्ति हलन्तस्य। हलन्तम् इति हलन्त वर्णः कः कथ्यते? व्यञ्जनवर्णः। व्यञ्जनवर्णः। तर्हि अग्निमीळे ळे ळे इत्यत्र व्यञ्जनवर्णः कुत्र अस्ति? अत्र तु स्वरवर्णः एव अस्ति ए। अत एव अहं कथयामि अत्र एतस्मिन् विषये किमपि अन्यत् न वक्तव्यम्, अहं तस्य विवेचनं करोमि। अत्र अस्ति किं यत् द्वयोः स्वरयोर्मध्ये यदा ड भवति तस्य उच्चारणं भिन्नं जायते। अतएव अग्निमीळे अग्निमीळे इत्यत्र मी इत्यत्र इकार अस्ति, दे इत्यत्र एकार अस्ति। अतः द्वयोः स्वरयोः मध्ये ड आगतमस्ति। अतएव तस्य उच्चारणं हिंदी दृष्ट्या अड़ भविष्यति, अग्निमीळे। परन्तु तस्मिन् समये कीदृशम् उच्चारणं भवति स्म इति तु प्रायः न स्मर्यते, अस्माभिः न ज्ञायते। परन्तु अस्य उच्चारणं वयं कर्तुं शक्नुमः। उत्कल भाषायां ते उत्कल इति न कथयन्ति, उत्कल। उड़िया जनाः उत्कल इत्यस्य उच्चारणं उत्कल उत्कल अणो अणो इत्थं कुर्वन्ति, अर्थात् वेष्टितं जायते। जिह्वा वेष्टित रूपेण यत् उच्चारणं करोति तदुच्चारणं भवति तस्य। अर्थात् द्वयोः स्वरयोः मध्ये यदा ड भवति तस्य उच्चारणं किंचित भिन्नं जायते। भाषायां भारती जी किंचित अस्मिन् सम्बन्धे महोदय ऋक् प्रातिशाख्ये अपि लिखितम् अस्ति। अहं विस्मरणं मया भवति। अत्र अस्ति ऋक् प्रातिशाख्य के अनुसार दो स्वरों के मध्य आए डकार के स्थान पर ये अड़ाकार नास्ति। अत्र तु लेखने अपि अक्षरम् अपि भिन्न प्रकारेण लिख्यते। अहं तु उक्तवानेव अग्निमीळे तत्र किं लिखामः? जोड़ा आम की तरह तत्र अल्लाह के जैसा थोड़ा। तर्हि ऋक्पात् प्रातिशाख्य ग्रन्थः कीदृशः भवति? षट् अङ्गानि सन्ति, वेदाङ्गानि सन्ति। तत्र प्रातिशाख्यानां चर्चा नास्ति। परन्तु ग्रन्थाः ये सन्ति ते शिक्षा ग्रन्थस्यैव पूरक ग्रन्थाः सन्ति। प्रातिशाख्य इति शब्दः कथं भवति? शाखासु शाखासु प्रति प्रातिशाख्य, अर्थात् विविधा शाखाः एकैकस्य वेदस्य विविधा शाखाः। तर्हि विविधा शाखासु किञ्चित् वक्तुमिच्छति? अस्य उच्चारण संबंधी लिखितम् अस्ति। इनके उच्चारण में जिह्वा मूर्धा के समीप आकर शीघ्रता से स्पर्श कर अगले स्वर के उच्चारण के लिए विवृत स्थिति में पहुंचती है, जिससे जिह्वा का अग्रभाग उलटकर द्रोणिका का रूप धारण कर झटके के साथ वायु को बाहर फेंक कर वापस लौट आती है। मूर्धन्य ध्वनि कथ्यते अत्र। को तो मैंने वेष्टित कहा, जिह्वा वेष्टित। हाँ महोदय, हाँ भवान् कथयतु। अत्र अद्य ध्वनि न आयाति सम्यक् रूपेण, अहं न श्रुतवती। क्या ध्वनि सम्यक् आगच्छति, सर्वे श्रुतवन्तः। मध्ये मध्ये दूरभाषाम् आगच्छति, तस्मात् कारणात्।
तर्हि किं भवति जिह्वा वेष्टित रूपेण पुनः पृष्ठभागे गच्छति तस्य उच्चारणं जायते। अतएव ड इत्यस्य उच्चारणं किमपि ण इति जातमासीत्। यथा उत्कल इत्यस्य उत्कलो, ते सर्वे उत्कलीयाः ये सन्ति ते उत्कलो इति कथयन्ति, परन्तु अत्र केऽपि कथयन्ति यत् ल इति भवति अग्निमीले। वस्तुतः अग्निमीले नास्ति, ईट् स्तुतौ अस्ति, अत एव ड अस्ति, परन्तु प्राकृत प्रकाशे हेमचंद्रेण उक्तमस्ति तलयोरभेदः रलयोरभेदः, अतएव ड ल द्वयोः मध्ये अभेद स्थितिः जायते। अतएव केचन कथयन्ति यत् अग्निमीले इति अस्ति, वस्तुतः अग्निमीले नास्ति, अस्ति ड अग्निमीले, परन्तु द्वयोः स्वरयोः मध्ये यदा जायते तदा तस्य उच्चारणं किंचित भिन्नं भवति। तस्मिन् विषये ऋक् प्रातिशाख्ये भारती महोदया उक्तवती यत् केन प्रकारेण ऋक् प्रातिशाख्ये कथं जिह्वा पृष्ठभागे गच्छति तदा विवृत रूपेण आगत्य पुनः उच्चारणं करोति। तर्हि इत्थं द्वयोः स्वरयोर्मध्ये यदा ड भिन्नतया उच्चार्यते तदा रूपेण किंचित उच्चारणं भवति। परन्तु तद्विषये अहमपि बहु स्पष्टतया न कथयिष्यामि यत् कीदृशम् उच्चारणं भवति स्म, परन्तु यथा वैदिकैः श्रुतमस्ति तत्र ते उच्चरन्ति अग्निमीळे पुरोहितम्। तत्र किमस्ति द्वयोः स्वरयोः मध्ये ड णोः अभवत्। तथैव यदा ध द्वयोः स्वरयोः मध्ये भवति, अस्य उदाहरणं न्यूनरूपेणैव वेदेषु प्राप्यते, परन्तु अस्ति तत्र तथैव अग्निमीळे इत्यत्र यथा अस्ति तत्र हलन्ति कृत्वा ह लिखितं भवति। इत्थम् एषः ध्वनिः अपि लिपिरूपेण वेदेषु प्राप्यते। तर्हि तत्र अस्ति ढ इत्यस्य द्वयोः स्वरयोः मध्ये ढ। हिंदी भाषायामपि एषः एव विषयः अस्ति। ड इत्यस्य ढ इत्यस्य उच्चारणं कदा भवति अढ इति द्वयोः स्वरयोः मध्ये। पढ़ाई पढ़ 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 में अ है, ढ में भी अ है, तो दो स्वरों के बीच में होने से पढ़। लेकिन ढक्कन ढक्कन में ढ के नीचे बिंदी नहीं होगी, कथम न भविष्यति यतो हि ढ तः पूर्वं कोऽपि स्वरः नास्ति तस्य आरम्भ। अतएव ड ढ इत्यनयोः मध्ये बिन्दुः यः भवति तेन कस्यापि शब्दस्य आरम्भ भविष्यत्येव नहीं, यतो हि पूर्वं तु कोऽपि स्वरः नास्ति। एषः एव विषयः अस्ति। यथा द्वितीयम् उदाहरणं ददामि। दण्ड दण्ड इत्यत्र ड अण ड आ किमस्ति? दण्डात् अग्रिम ये तर्हि ड अस्ति, या डतः पूर्वम् अण अस्ति, स्वरः नास्ति। अतएव दण्ड इत्यस्य डा इत्यत्र बिन्दि न भविष्यति। जो कथं न भविष्यति? यतो हि डा इत्यस्य पूर्वं स्वरः नास्ति, तत्र व्यञ्जनम् अस्ति। तर्हि एषः एव विषयः अस्ति। अतएव द्वयोः स्वरयोर्मध्ये
यः ड भवति सः ण इति रूपेण उच्चारितः भवति। पुनः ढ इति ढ इति रूपेण उच्चारितः भवति। वैदिक भाषायाम् अस्ति, परन्तु आश्चर्यम्, यत् लौकिक संस्कृते ढ ड इत्यनयोः मध्ये बिन्दुः न भवति। अत एव यदि भवन्तः सर्वे यदि ड ढ इत्यनयोः मध्ये अधः बिन्दुं प्रयच्छन्ति तन्न करणीयम्। लौकिक संस्कृते एषः ध्वनिः नास्ति नास्ति कदापि। ड ढ इत्यनयोः अधः बिन्दुः न भवेत्। यदि बिन्दुः प्राप्यते भवन्तः तं न स्वीकुर्वन्तु, तत् उचितं नास्ति। अत एव दृढव्रतः महोदय महोदय रामचलः वदनस्मि। कथयतु। तर्हि यत्र लौकिक संस्कृते न स्वीकुर्वन्ति परन्तु हिन्दी भाषा अन्येन भाषायाम् आगच्छति। तदेव तु अहम् उक्तवान्। यत् आश्चर्यम् अस्ति यत् वैदिकतः लौकिक संस्कृतम् अस्ति, परन्तु लौकिक संस्कृते एषः ध्वनिः नास्ति। परन्तु लौकिक संस्कृततः अन्यासु भाषासु एषः ध्वनिः आगतः, अर्थात् साक्षात् वेदतः एव एषः ध्वनिः अन्यासु भाषासु आगतः अस्ति। अर्थात् तत्र साक्षात् प्रभावः वेदस्य एव अस्ति, वैदिक भाषायाः एव अस्ति। तत्र मध्ये लौकिक संस्कृतं यदा आगच्छति तस्य प्रभावः तत्र नास्ति। अस्तु, एषः विषयः तु भाषाविज्ञानस्य अथवा व्याकरणस्य अभवत्, परन्तु अकस्मात् एषः शंका निवारणं जातं गुरुजी। नहीं, एषः विषयः सूक्ष्मः अस्ति, परन्तु तस्य ज्ञानं भवेत्। आं गुरुजी। तर्हि रूढवंशः, अत एव ढ रूढवंशः इति न भविष्यति। हिन्द्यां यदि कथयामः लिखामः तत्र ढ इत्यत्र अधः बिन्दुः, परन्तु संस्कृते बिन्दुः न स्यात्। अतएव उच्चारणे अपि रूढवंशः इति संस्कृते, परन्तु हिन्द्यां रूढवंशः, यतोहि ढ इत्यत्र अधः बिन्दुः अभवत्। स्पष्ट। अर्थात लोके यः प्रियः भवेत्, शुचिः भवेत्, पवित्रता, तस्य आचरणे पवित्रता विद्यमाना भवेत्, सः वाग्मी भवेत्, स्वकीयं विषयं स्थापयितुं यः उचितः भवेत्, सम्यक् रूपेण सः स्वविषयं स्थापयितुं सः सम्यक् रूपेण तस्य सः स्थापनं यः कुर्यात्। पुनः रूढवंशः, उत्तमे कुले यस्य जन्म भवेत्। पुनः स्थिरः, स्वकीये कार्ये यः स्थिरः भवेत्, अर्थात् प्रतिदिनं सः परिवर्तनं न कुर्यात्। मम एकः सहपाठी आसीत्, हास्यरूपेण सर्वदैव कथयति स्म, सः वारं वारं परिवर्तनं करोति स्म स्वकीयस्य सिद्धान्तस्य। सः कथयति स्म यत् बड़े लोगों की बात और पीपल की बात जितना डोले उतना अच्छा है। एकदम सम्यक नास्ति। पीपल के पात पर थोड़ी भी हवा लगती है तो तुरंत डोलने लगता है, तो वो कहता था कि नहीं, बड़े लोगों की बात भी इसी तरह से बदलती रहनी चाहिए। तन न भवे अत्र किमस्ति, यः स्थिरः भवेत्,
स्वकीय सिद्धान्ते यः स्थिरः भवेत्। भर्तृहरिणा उक्तमस्ति मनश्चेकं वचश्चेकं कर्मण्येकं महात्मनः। महात्मानः ये भवन्ति ते मनसि एकं कर्मणि एकं वचसि अपि एकम्। यदि ये दुरात्मानः भवन्ति मनस्यन्यत् वचस्यन्यत् कर्मण्यन्यत् दुरात्मनः। दुरात्मानः मनसि अन्यत् कर्मणि अन्यत् वचसि अन्यत्। तर्हि इत्थं न भवेत्। अतः एव स्थिरः अर्थात यह अद्य यत् उक्तवान् तत्र आवश्यकतानुसारं परिवर्तनं भवति, समयानुसारं परिवर्तनं क्रियते, परन्तु इत्थं न भवेत् यत् प्रातःकाले यदुक्तं सायङ्काले तस्य खण्डनं कृतवान्, न, इत्थं न भवेत्। तर्हि अत एव स्थिरः पुनश्च युवा भवेत्, नायकः युवा भवेत्। अग्रे अस्ति बुद्ध्युत्साह स्मृति प्रज्ञा कला मान समन्वितः। बुद्धि, उत्साह, स्मृति, प्रज्ञा, कला, मान समन्वितः। तर्हि एभिः गुणैः सह समन्वितः स्यात्। के गुणाः सन्ति? बुद्ध्या सह उत्कृष्टः सः भवेत्, उत्साह युक्तः भवेत्, स्मृतिशीलः भवेत्, प्रज्ञावान भवेत्, कलामज्ञः भवेत्, मान युक्तः च भवेत्। अर्थात् बुद्ध्यां सह उत्कृष्टः भवेत्। तस्य बुद्धि एतादृशी भवेत् येन सः समाजे पूजितो भवेत्, तथैव उत्साहयुक्तः भवेत्। उत्साह वस्तुतः वीररसस्य स्थायी भावः अस्ति। वीररसस्य स्थायी भावः अस्ति, अर्थात यह वीरः भवति सः उत्साहयुक्तः भवेत्। उत्साहयुक्तः अर्थात पराक्रमशीलः न, वीरः अर्थात पराक्रमशीलः न, अपितु उत्साहयुक्तः। पराक्रमः अपि उत्साहस्य एकं स्वरूपम् अस्ति, परन्तु उत्साहे बहवः विषयाः आगच्छन्ति। अतः एव वीररसस्य स्थायी भाव विषये उत्साहः प्रतिपादितः अस्ति। मया मुद्राराक्षस नाटके प्रतिपादितम् अस्ति यत् चाणक्यः तस्य नायकः अस्ति, चंद्रगुप्तः नायकः नास्ति इति मया विवेचनं कृतमस्ति। परन्तु एका समस्या आगता यत् यदि सः नायकः अस्ति तर्हि कीदृशः नायकः? भरतेन उक्तमस्ति यत् नायकः त्रेधा भवति, दान दया युद्ध भेदेन। दानवीरः भवेत्, युद्धवीरः भवेत्, दयावीरश्च भवेत्। परन्तु अग्रे गत्वा अत्रैव मिलिष्यति 10 रूपके एव धर्मवीरः। तर्हि दान दया धर्म, दानवीरः, दयावीरः, धर्मवीरः, युद्धवीरश्च, इत्थं 4 वीराः अत्र उक्ताः सन्ति। एषः विषयः एव प्रायः सर्वत्र मिलति। विश्वनाथेनापि साहित्यदर्पणे एषः विषयः उक्तः अस्ति। अन्येपि नाट्यशास्त्रे
काव्यशास्त्रेषु नाट्यशास्त्रेषु च एते चत्वारः वीराः उक्ताः सन्ति। परन्तु पण्डितराज जगन्नाथः रसगंगाधरे उक्तवान् अस्ति यत् वीराणां केवलं चतुर्धा भेदः एव भवितुं नार्हति, अपितु पाण्डित्यवीरः, सत्यवीरः, बलवीरः, क्षमावीरश्च एते चत्वारः अन्येऽपि वीराः भविष्यन्ति। इत्थम् अष्टवीराः: दानवीरः, दयावीरः, युद्धवीरः, धर्मवीरः, पाण्डित्यवीरः, क्षमावीरः, बलवीरः, सत्यवीरः। इत्थम् अष्टभेदा वीरस्य भविष्यन्ति। अर्थात् अष्टविध रूपेण तस्मिन् उत्साह भवेत्। परन्तु मया अस्य विवेचनं कृतमस्ति स्वकीय शोधकार्ये यत्किं चाणक्यः एभिः गुणैः युक्तः अस्ति किम्? मया प्रतिपादितं यत् न। तर्हि रसगंगाधरकारेण पंडितराज जगन्नाथेन तत्र उक्तमस्ति यत् इत्थम् एव अन्येऽपि वीराः भवितुम् अर्हन्ति। अर्थात् अष्ट प्रकारकाः एव वीराः न भविष्यन्ति, अपितु अष्टाधिकाः वीराः भवितुम् अर्हन्ति। तम् एव तत्त्वं स्वीकृत्य मया विवेचनं कृतं यत् अस्माकं यः नायकः अस्ति चाणक्यः, सः राजनीतिविदः अस्ति। अतएव राजनीतिविदस्य मया स्थापना कृता अस्ति। तत्र प्रतिपादितमस्ति यत् चाणक्यः यः नायकः अस्ति सः राजनीतिविदः। तर्हि एते ये गुणाः सन्ति ते उत्साहाः सन्ति। अरे उत्साह अर्थात वीरत्व भावना नायकेषु भवेदिति। तर्हि उत्साह पुनः बुद्ध्युत्साह स्मृति स्मरणं सम्प्रति उक्तवान्, किञ्चित् कालानन्तरं विस्मरणं जातम्। यत् करणीयम् आसीत् तद्विपरीतं कृत्यं कृतं। कथं? स्मरणमेव। स्मरणे सम्यक् स्मरणे तस्य दोषः आसीत्, तथापि न भवेत्। पुनश्च प्रज्ञा, प्रज्ञावान्, प्रकृष्टं ज्ञानं, प्रज्ञा तस्य स्त्रीलिङ्गे प्रज्ञा इति उक्तमस्ति। यत् प्रतिभा का भवति, अस्यापि विवेचनं काव्यशास्त्रे हेतूनां विवेचने काव्यस्य हेतुः कः, तदर्थम् एषः पंडितराज जगन्नाथः कथयति यत् प्रतिभा एव केवलं कारणम्। प्रतिभायाः उत्पत्तौ अन्यानि कारणानि भवन्ति, परन्तु प्रतिभा एव कारणं। प्रतिभा का भवति? तत्र उक्तमस्ति नवनवोन्मेषशालिनी प्रज्ञा प्रतिभावता। प्रज्ञा एव यदा नवनवोन्मेषशालिनी, अधुना इनोवेशन इति शब्दः बहु प्रचलितः अस्ति। तर्हि इनोवेशन मध्ये यः उत्कृष्टः भवति तादृशः जनः प्रतिभावान् भवति इति साम्प्रतिके समये वयं वदिष्यामः। तर्हि प्रज्ञा, कला, कला का कलयति इति कला विषये वेदेषु शिल्प शब्दः आगतः अस्ति, परन्तु वात्स्यायनेन सर्वप्रथमं सम्भवतः कला इति शब्दस्य व्यवहारः कृतः अस्ति। तेन चतुष्षष्टिकलानां विवेचनं कृतमस्ति, परन्तु यजुर्वेदे पतये जब मुरझाया तब बह्व्यः कलाः वर्णिताः सन्ति। अन्येषु स्थानेषु अपि वैदिक साहित्ये
यत्र तत्र कलानां विवेचनं प्राप्यते तर्हि कलाकारः अपि नायकः भवेत्। पुनश्च मानसमन्वितः। सम्मानं यदि नास्ति तर्हि कीदृशः जनः? अतः एव मानाभिमानी अपि सः भवेत्। पुनः शूरः, वीरः, दृढश्च यं तत्त्वं प्रतिपादितवान् तत्र स्थिरः भवेत्। स्थिरः पूर्वम् आगतः अस्ति, स एव भावः अत्रापि अस्ति। दृढतया स्वकीये वचने स्थितः यः भवति सः दृढः, तेजस्वी, तेजयुक्तः। लालू इत्यस्य पुत्रः न, तेजस्वी अर्थात् तेजयुक्तः। शास्त्रचक्षु, तत्र भारविना उक्तमस्ति राज्ञः कृते चारचक्षुषः, चाराः एव चक्षुंसि येषां ते चारचक्षुषः, अर्थात् गुप्तचराः एव येषां नेत्राणि भवन्ति। परन्तु अत्र किमस्ति? शास्त्रचक्षुषः। शास्त्रद्वारा किं यस्य नास्त्यन्ध एव सः। यः शास्त्रं न जानाति सः नेत्रयोः विद्यमानत्वेपि अन्धः अस्ति। तर्हि अत्र किं सः एव विषयः उक्तः अस्ति, शास्त्रचक्षुषः। शास्त्रद्वारा यः नेत्रं स्वीकरोति तेन सः पश्यति। इत्थं शास्त्रचक्षुषः अन्ते च धार्मिकः भवेत्। तर्हि इत्थं नायकः कीदृशः भवेत्? सः विनीतः भवेत्, मधुरः भवेत्, त्यागी भवेत्, दक्षः भवेत्, प्रियंवदः भवेत्, रक्तलोकः भवेत्, शुचिः भवेत्, वाग्मी, रूढवंशः, स्थिरः, युवा, बुद्धि, उत्साह, स्मृति, प्रज्ञा, कला, मान समन्वितः भवेत्, शूरः भवेत्, दृढः भवेत्, तेजस्वी स्यात्, शास्त्रचक्षुः स्यात्, अधार्मिकश्च स्यात्। इत्थम् अनेन प्रकारेण नायकस्य गुणानां विवेचनम् अत्र कृतमस्ति। भवतु। अद्य तु केवलं बहु लघु एव विषयः प्रतिपादितः अभवत्। तथापि यदि कोऽपि प्रश्नः स्यात् भवेत्। जी महोदय, नमो नमः। रामचलः वदनस्मि। नमः। अत्र नेता विषये, अत्र गुणविषये अत्र विवेचनं जातं, परन्तु अस्य क्रमे किमपि भिन्नता अस्ति या समीचीनं क्रमः अस्ति? यथा क्रमस्य आवश्यकता तथा नास्ति। यतोहि छन्दोमयतायाः कृते ये आचार्याः भवन्ति ते कमपि विषयं कुत्रापि स्थापयन्ति। अतः एव क्रमः इत्थं नास्ति। एते सर्वे क्रमाः समानाः एव महत्त्वपूर्णाः सन्ति। अतः एव मद्दृष्ट्या अत्र क्रमस्य कापि आवश्यकता नास्ति। अहं चिन्तितं कि धर्मार्थ काम मोक्ष यथा भवति तथा तु नास्ति अत्र। न तथा समीचीनं। कोऽपि अन्यः? भवतु। नाम एकः प्रश्नः मम अस्ति यत् किम् अनेन प्रकारेण सम्पूर्णस्य दशरूपकस्य वाचनं भवेत् अथवा केचन अंशाः ये महत्वपूर्णाः सन्ति तेषां विवेचनं भवेत्।
यतो हि अनेन प्रकारेण तु बहु समयः आवश्यकः भविष्यति। नायकस्य विवेचनं महत्वपूर्णम् अस्ति, परन्तु नायिकायाः विवेचनं बहु महत्वपूर्णं तथा नास्ति। अतएव बहुषु स्थानेषु नायिका विवेचनस्य पाठ्यक्रमे व्यवस्था न भवति। तर्हि तत्र भवन्तः विचार्य कथयिष्यन्ति, यतो हि अग्रे 10 रूपकाणि यानि सन्ति, तर्हि तत्र रूपकेषु के भेदाः भवन्ति, किं किं तत्र रहस्यमस्ति, तस्य प्रतिपादनम् आवश्यकम् अस्ति। पुनश्च रसविषये विवेचनम् आवश्यकम् अस्ति। यद्यपि रसविषये विवेचनम् अन्येषु काव्यशास्त्रीयग्रन्थेषु अपि प्राप्यते, तर्हि तस्य विवेचनम् अन्यत्रापि प्राप्यते। तथापि यदि भवेत् तर्हि अस्य विवेचनमपि करणीयम् अस्ति। परन्तु अत्र महत्वपूर्णं प्रतिभाति यत् 10 रूपकाणां विवेचनं भवेत्। किं नाम नाटकं, किं नाम प्रकरणं, किं नाम भाणः, किं नाम समवाकारः। तर्हि चिन्तयन्तु, अधुना तु नायकस्य विवेचनं भवेत् पूर्वं, तदनन्तरं मम इच्छा वर्तते महोदय कि बौद्धशास्त्रचिन्तकः, अतः एव भवान् यदि यत्किमपि पाठयिष्यति तर्हि उत्तममेव भविष्यति। यत् अस्मिन् विषये भवन्तः एव पाठयन्तु सम्यक्तया। यदि आवश्यकं वर्तते चेत् पाठयन्तु, न चेत् अहं कदापि इत्थं न कथयामि अहं पाठनं करोमि। कदापि मम मुखात् इदं न आगच्छति। अहं कथयामि अस्य विवेचनं करोमि। यतो हि भवन्तः सर्वेपि उत्कृष्टाः सन्ति। अहम् अध्यापनं कथं करिष्यामि, तस्य विवेचनं भवति। मध्ये मध्ये भवन्तः अपि स्वकीयं ज्ञानं तत्र स्थापयन्ति। अहमेव ज्ञानी अस्मि इति नास्ति। न तथा नास्ति। भवतः विचारः मया ज्ञातः। प्रणमामि सर्। ये मुख्याः विषयाः सन्ति तेषामेव विवेचनं भवतु। अजे तथा ये गौण विषयाः सन्ति तेषां संक्षिप्त क्षेपकरूपेण तत्र भूत्वा अग्रे गच्छामः। इदमेव करिष्यामि, अन्यथा अस्य समापनमेव न भविष्यति। जी जी। मध्येपि कुत्रापि विरामः करणीयः भविष्यति। अधुना कति कालपर्यन्तम् एषः कार्यक्रमः प्रचलति इत्यस्य विषये तु ज्ञानं नास्ति। भवतु, अहं पश्यामि। भवान् चतुर्भाणी सम्बन्धे उक्तवान्, तस्य रचनाकारः कः अस्ति? भाणाः सन्ति। चतुर्णामपि भाणानां भिन्ना भिन्ना रचनाकाराः सन्ति। यदि भवती कथयिष्यति तर्हि श्वः चतुर्भाणीम् अहं प्रदर्शयिष्यामि। तत्र के महोदय, बहु सम्यक् भवति। नाम अस्ति, अहम् अधुना नाम स्मरामि। एकं भाणम् अस्ति अभिराज राजेन्द्र मिश्रस्य अपि फण्टुश्चरित भाण। अधुनापि केचन भाणाः निर्मिताः सन्ति, परन्तु चतुर्भाणी अतीव प्रसिद्धा अस्ति। तत्र चतुर्णां भाणानां समाहारः श्वः प्रदर्शयिष्यामि। तस्मिन् विषये अहं किञ्चित् कथयिष्यामि। धन्यवादः। भवतु शान्तिपाठः भवेत्। आं महोदय। शुभङ्कर पाण्डे महोदय। शुभङ्कर पाण्डे महोदय। भवानेव करोतु। आं महोदय, करोमि इदानीं। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। आं नमो नमः महोदय। नमो नमः आचार्य।
प्रणमामि सर महोदय मध्ये मध्ये कोऽपि भिन्नः अपि विषयः आगतः